अथ पञ्चदशोऽध्यायः। कर्मविपाकः। नामधारक उवाच। पतितस्य ततो जातं किमु हीनोऽप्यनुग्रहात्। श्रीमद्भगवतो वेदशास्त्रज्ञोऽस्मीति योऽब्रवीत्। सिद्ध उवाच। प्रसादात् सद्गुरोर्ज्ञानी भूत्वा पतितो हरिं। ब्राह्मणस्यापि मे कस्मादधः पातो भवद्धरे। श्रीगुरुरुवाच। कर्मणा भ्रममाणस्य यन्त्रवत् पुण्यपापतः प्रकृत्या यत्तचेष्टस्य जन्तोरूर्ध्वमधो गति। गुरुमाता पितृस्त्यर्भधर्माचारकुलेश्वरान् यो जहाति मुधा सोऽपि जीवहिंस्रोऽनृतप्रियः। खलः कन्याश्वगोक्रेता गृहग्रामवनाग्निदः। त्यक्तश्राद्धः परान्नाशीः कालाप्तातिथिहापकः। सद्विप्रदेवतीर्थार्च्य वेदशास्त्रादिनिन्दकः। तडागकूपारामाध्वक्रतुध्वंसी व्रताः भुक्। श्राद्धार्च्याहाम्बुपर्वान् हि स्त्रीभुग्विश्वासघातकः। दत्तदानहरस्वोक्तव्यस्ताचारोऽन्यकर्मकृत्। स्वपुण्यपरपापास्यो दम्भाद्यैः सत्त्वदर्शकः। खलहिंस्रस्तेयि सङ्गी घातज्ञो जारणादिकृत्। ज्ञानं विना चिकित्साशी कर्मभ्रष्टोऽन्यतापकृत्। इत्याद्याः प्रेत्य नरकं भुक्त्वा चण्डालयोनिगाः। क्रोधी शूद्रीरतस्त्यक्तनित्यनैमित्तिकक्रियः। वृषगो वृषलीसक्तो रसगो वेदविक्रयी। अदत्त्वेषं कपिलगो दुग्धपोतिनिषिद्धभुक्। प्रतिग्रही पराजीवजीवी सन्ध्याशयी कुवाक्। इत्याद्या ब्राह्मणास्तेऽपि पूर्ववत् सम्भवन्ति हि। जीवजातिमिताः सन्ति नरका एकविंशतिः। तेषु श्रेष्ठा जीवपापविपाका अन्तकालये। तेष्वन्तकः क्षिपत्येतान् पापिनः पापभुक्तये। त्यक्त्वा पुष्टमपीह वर्ष्मकलुषी यान्यातनाङ्गेन तृट्। क्षुच्छीतोष्णसुपीडितो यमचरैर्बद्धो यने दुर्गमे। मूर्च्छन्तर्जनताडनादिभिरसन् वैवैतरिण्यर्दितो। भुङ्क्ते याम्यमवाप्य राष्ट्रमवशस्तां यातनां नारकीम्। ततो योऽन्यन्तरे याति भुक्तदुःखोऽप्यघांशतः। प्रायशो वासना भूम्नो भूतप्रेतपिशाचताम्। हुन्तुङ्काराद् गुरोर्विप्राभिभवाद् ब्रह्मराक्षसः। गर्दभो हीनसेवी स्यात् कुक्कुटोऽतिथिहापकः। उष्ट्रोऽर्थहृद्वनचरः फलपत्रार्थहृद् मधुदंशः फलं गृध्रोन्नमाखुश्चातको जल। गन्धाञ्छुच्छुन्दरी धान्यं शलभोलिर्विषं तथा।
कृमिः कीटः पतङ्गः स्यात् स्वर्णं हृत्वा तृणं पशुः काको निर्मन्त्रभुग्गृध्रो मित्रधृग्दाम्भिको बकः इत्याद्या बहुशो योनिर्भुक्त्वा रुग्णा भवन्त्यथ हृद्रोगी परहृद्भेत्ता गुरुत्यागी महामयी क्षयी तु ब्रह्मः कुष्ठी स्वर्णहृत् पुस्तकापहा जन्मान्धो विश्वासघाती वमी गण्डी गणार्थहृत् अपुत्रोऽन्यार्थहृद्वस्त्रहृच्छ्वित्री चानृती कुवाक् गुल्म्यन्न हृत्कुरुङ्मांसभोक्ता क्वास्यस्तु तैलहृत् पामी फलादिहृच्छ्वित्री कांस्यकार्पासलोहहृत् देवार्थहृत् पाण्डुरोगी रोगाः सर्वेऽत्र पापतः परस्त्र्यालिङ्गनाज्जन्मशतं श्वातद्भगेक्षकः अन्धो बन्ध्वङ्गना भोगी गर्दभोहिश्च दुर्धिया परस्त्र्यालिङ्गनान्नूनं हृद्रोगी ह्यष्टधारतिः श्वामातुलसखिस्त्रीभुक् कृमिः स्यादौपपत्यतः स्वैरिण्योऽपि स्त्रियश्वादियोनिं गत्वा व्यथन्त्यलम् इति संवादमाकर्ण्य गुरुं प्राह त्रिविक्रमः ज्ञानाद्वाज्ञानतो जातं कथं पापं प्रणश्यति श्रीगुरुरुवाच पश्चात्तापेन संशुद्धिः प्रायश्चित्तादिभिः पुनः सदस्युच्चार्य पापं स्वं ब्रह्मदण्डं निधाय च सभ्याज्ञया क्षौरपूर्वं कृतपापानुसारतः कृच्छ्राब्दादिचरेच्छक्त्या शक्तो गोर्घादिना शठः स्वल्पं तीर्थे दशस्नानाद्विशतास्वायमैरघं स्वर्णदानात् प्रणश्येत सद्गुरोर्दर्शनान्महत् त्र्यहं दिवा त्र्यहं सायं त्र्यहमद्यादयाचितम् नाद्यात् त्र्यहं कायकृच्छ्रो युत गायत्रिका जपात् सहस्रहवनाद्वापि द्वादशद्विजभोजनात् गोदानाच्छक्तितोर्घाद्वा प्राजापत्यः प्रसिद्ध्यति द्वादशद्युः पञ्चदशग्रासा भोज्याः सदा निशि मासाच्छुद्धिः स्वल्पभुज्या क्षीराज्याद्याशनैश्च वा बिल्वाश्वत्थाब्जदर्भाम्बुपानात् तीर्थाटनादपि वाराणसी स्नानमात्राल्लीयन्ते पापकोटयः अन्यतीर्थे त्वनुष्ठानाद्रामेश्वरसमीपतः अब्धिस्नानाद् ब्रह्महत्या कृतघ्नाद्यघसंहृतिः लक्षसङ्ख्याकगायत्री जपान्मद्यपसंशुचिः कोट्या ब्रह्मघ्नोष्टलक्षैर्गुरुतल्पगतस्य च सप्तलक्षात् स्वर्णहर्तुः पावमानीभिरप्युत इन्द्रं मित्रं शुनश्येपसूक्तं पौरुषशान्तिके त्रिसुपर्णं नाचिकेतमघमर्षणवैष्णवे मासमात्रं जपेत् स्वल्पे षण्मासं च महत्यघे
चान्द्रायणं चरेद्ग्रासानेकैकं वर्धयेत् सिते पक्षेऽन्यके ह्रासयेत्तैः शुचिर्गव्याशनेन च गोमूत्रं गोमयं क्षीरं दध्याज्यं सकुशोदकं मिलित्वा मन्त्रवद्धुत्वा पिबेत् सर्वाघशान्तये उभौ समं ह्यन्यतरकृताघेणापि दम्पती लिप्यते पापि संसर्गी सोऽपि पापी भवेत् समः प्रायश्चित्तानि चीर्णानि दुष्टं हरिपराङ्मुखं नदीवसौरभाण्डं न निष्पुनन्ति कथञ्चन इति त्रिविक्रमं प्रोक्त्वा पतितं प्राह सद्गुरुः प्राङ्माता पितृसन्त्यागाल्लब्धा चण्डालतात्र ते मासमात्रं नदीस्नानात् प्रेत्य विप्रो भविष्यसि प्राहान्त्यजो योजय मां त्वदृक्पूतं द्विजातिषु। श्रीगुरुरुवाच भूत्वापि पतिताद्वृद्धो देहस्ते संस्कृतो शुचिः वदन्ति पतितं नत्वा मन्यत् प्रोक्तं कथं त्वया विश्वामित्रः पुरा क्षत्रो देवर्षित्वं तपोबलात् देवान्ययाचे प्रोक्तं तैर्वसिष्ठात् स्वीकुरुष्व तत् वसिष्ठेनापि हीनत्वान्न दत्तं तत्सुताञ्छतं हत्वा तं हन्तु कामो भूच्छङ्कितो ब्रह्महत्यया तदाज्ञया तपस्तप्तं तत्तु मेनकया हृतं विश्वामित्रः पुनस्तप्त्वा दग्धाङ्गो भूदृशीश्वरः तस्माद्भवान्तरे तेस्तु ब्रह्मत्वं गच्छतेस्तु शम्। पतित उवाच जाते स्वर्णे यशः पश्चात् कुतो यस्तद्वदप्यहम् सिद्ध उवाच तच्छ्रुत्वा श्रीगुरुर्विप्रभ्रान्त्या दूरात् स्त्रियं सुतान् वारयन्तं वीक्ष्य शिष्यमाहामुं स्नापयद्रुतं तदा लुब्धद्विजेनैष स्नापितः पतितः स्वकैः सहागाद्विस्मृतप्राप्तज्ञानो हीनो निजालयम्। त्रिविक्रम उवाच पतितोऽपि कृपादृष्ट्या पावितस्नानमात्रतः कथं स पूर्ववज्जातो भगवन् छिन्धि संशयम्। श्रीगुरुरुवाच क्षिप्तं भस्मार्पितं ज्ञानं विनष्टं क्षालनात्तु तत् इयान् भस्मप्रभावः प्राग्वामदेवो महामुनिः वने चचार तं प्राप्तुमागतो ब्रह्मराक्षसः स्पर्शमात्रात् प्रशान्तो भुज्ञाताखिलनिजोद्भवः। ब्रह्मराक्षस उवाच प्राक् श्रीमत्तोऽस्मिराट्कामी ब्राह्मणाद्यन्त्यजातिजाः भुक्ता श्रेष्ठा स्त्रियोल्पाश्च सहैकैकामनन्तशः हठाद्दानादिनानीय भुक्ता मद्राष्ट्रसंस्थिताः नरा राष्ट्रान्तरं जग्मुः सस्त्रीका दोषकातराः
ततो रुग्णस्य मे राज्यमाक्रान्तं शत्रुभिस्ततः कृच्छ्रात् प्रेत्य मया भुक्ता पितृभिः सह दुर्गतिः प्रेतो व्याघ्रश्चाजगरः सालावृक उसूकरः सरठश्वाक्रोष्टुमृगौ कुक्कुटः कपिचिल्लकौ नकुलः काकरुक्षश्च कुक्कुटः खर ओतुकः भेकः कूर्मो मत्स्य आखुर्घूको हस्तीहराक्षसः एता योनिर्मया भुक्ताः कृच्छ्रात् क्षुत्रुट् प्रपीडितः त्वामत्तुमागमन् सद्यः शान्तो जातोऽस्म्यदः कथम्। वामदेव उवाच अङ्गे भस्मास्ति तत्स्पर्शाज्ज्ञानं जातं तवादितः तन्माहात्म्यमिदं यत्तु सदा प्रीत्या शिवो दधौ पुरैको द्राविडे विप्र औपपत्ये हतो बहिः त्यक्तस्तत्रैव भस्माक्तश्वस्पर्शाद्भस्मभूषितः असूञ्जहौ तदा प्राप्तान् याम्यान् दूतान् निवार्यतम् भस्मदग्धमलं शैवा दूता निन्युः शिवान्तिकम्। राक्षस उवाच एवं चेद्भस्ममाहात्म्यं तत्स्वीकर्तुं समुत्सहे तन्निर्माणप्रकारं मे शंसधार्यं कथञ्च तत्। प्राग्ब्रह्मभ्योऽर्पिता वार्ता वाप्याद्या निर्जलस्थले रचितास्तत्फलं त्वेतत् पापान्ते तव दर्शनम्। वामदेव उवाच त्र्यक्षंसायुधपङ्क्तिहस्तमहिषत्सूत्रं शिवं श्वेतभं पञ्चास्यं च कपर्दिनं स्मितमुखं वैयाघ्रचर्माम्बरं चार्वम्बान्वितमिन्दुभालमु शिरोगङ्गं गणाद्यन्वितं स्वस्थं प्रेक्ष्य सनत्कुमारमुनिराण्णत्वा ब्रवीत् प्राञ्जलिः जयेश्वरानन्तहराजशम्भो जगन्निदानाल्पकसाधनं नः मुक्त्यै शिवोपादिश दुष्कराणि प्रोक्तानि सर्वाणि तु साधनानि। शिव उवाच दर्शनात् परिहृत्याघं भुक्त्वा संविधिवद्धृतेः भस्मनः पुरुषोऽह्नाय जीवन्मुक्तो भवत्यलम् यज्ञोत्थं वा करीशोत्थमग्निरित्यादिमन्त्रितं धार्यं त्र्यायुषमित्येतैरङ्गुलीभिः प्रतिस्थलं त्रिपुण्ड्राभ्रूसमारेख्या वर्णादिस्मृतिपूर्वकं त्र्यर्णास्त्रिदेवास्त्रिगुणास्त्रिरात्मानस्त्रिशक्त त्रिच्छन्दसस्त्रिलोकास्त्रिवेदास्त्रिश्रवणाः स्मृताः सर्वाघहृत्सदा सर्वैर्धार्यं तद्विधिवन्नरैः भक्त्या ज्ञेनापि तद्धार्यं तारकं नापरं ह्यतः परस्त्रीगो निन्दकोऽसन् क्षेत्रहृत्परपीडकः गृहदाही मृषावादी खलो वेदरसक्रयी नीचाच्च दुष्प्रतिग्राही
वृषलीविधवादिगः ज्ञानाज्ञानकृताघोऽपि मुक्तः स्याद्भस्मधारणात् भस्मत्रिपुण्ड्ररुद्राक्षैः स्वः पूज्यो नापुमर्थदैः सहस्रप्राक् परोत्पत्तिदोषघ्नं व्याधिनाशनम् तीर्थाप्लुतिजपाधिक्यफलदं भस्मधारकम् स्वरादिलोकं नीत्वान्ते शैवे स्थापयति ध्रुवं सनत्कुमारसुलभं तारकं भस्मधारणम् एवं सनत्कुमारेश संवादस्ते मयोदितः तस्मात् त्वं परिधत्स्वाङ्गे भस्मेत्युक्त्वा ददौ मुनिः राक्षसोऽपि तदादाय भस्माङ्गे विधिवद्दधौ तदैव राक्षसीं हित्वा तनुं मुक्तोऽभवत् क्षणात् तदैवाप्तं विमानं स तेनागात्तत्क्षणाद्दिवम् तस्मान्मुने भस्मशक्तिं ज्ञात्वाङ्गे धेहिमुच्यसे एवं गुरुक्तं ह्यभिगृह्य हृष्टो भक्त्योऽपि सङ्गृह्य तमाज्ञयागात् त्रिविक्रमोऽन्येऽपि हि तत्प्रमाणं मत्वोत्तमं चेरुरथो तथैव एवं गुरुक्तं ह्यभिगृह्य हृष्टो भक्त्योपसङ्गृह्य तमाज्ञयागात् त्रिविक्रमोऽन्येऽपि हि तत्प्रमाणं मत्वोत्तमं चेरुरथो तथैव एवं क्रियाविपाकोऽयमीदृक्श्रुतिभयङ्कर दण्डधृग्यातना तस्मात् श्रेय एव सदाचरेत् इति श्रीद्विसाहस्र्यां श्रीगुरुचरिते कर्मयोगे कर्मविपाकोपदेशो नाम पञ्चदशः अवधूतचिन्तन श्रीगुरुदेवदत्त।